ब्रह्मणे नमस्ते वायुः त्वमेवं प्रत्यक्ष्यं ब्रह्मवादिशं सत्यमवादिशं तन्मावेद तद्भक्तारमाभेतुमाभेर्माम् आवेः शान्तिः नमः वाचेया शोधिता याचाः नुदिता तस्मै भाषे नमः नमो भाषे नमो भातस्पतये नमर्षभ्यो नमः मन्त्रपतेभ्यो मन्त्रपतयः पराधन्नाशो प्राणापानो मृत्योर्मा भातो प्राणापानो मामाशिष्ठेम् मधुमनिष्ये मधुशनिष्ये मधुवक्ष्यामि मधुमतेम् देवेभ्यो वाचमभ्यासगम् शिवामनिष्ठ्यानाम् तन्मा भवन्तु शोभाये पितरो नमदन्तो ॐ शान्तिः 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 प्रियाःभ्यायनन्धरायायः सर्वस्तोमोद्रितः रात्रमुत्तमहर्भवते सर्वस्य व्याप्तये सर्वस्य सिद्धये सर्वमेव तेनाःभवते सर्वं जयते ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमः प्रचोदयात् ॐ प्रियाःभ्यायनन्धरायायः सर्वस्तोमोद्रितः रात्रौ उत्तमहर्भवते सर्वस्य व्याप्तये सर्वस्य सिद्धये सर्वमेव तेनाप्नोति सर्वं जयते సైడ్ పడితే దర్శనమా